गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाकृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यं स्मृत्वा स्मृत्वा पशुपसुदृश प्रेमभारप्रणुन्याः कारुण्येन त्वमपि विवश प्राकिणोरुद्धवन्तं किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रथितपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुस रमयामासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्ष्य श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयु दृष्ट्वा जैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूजुः सौजन्यादीन् निजपरभिदाम् अप्यलं विस्मरन्द्य श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहचवचसां विस्मरेल्कान्दका वा रासक्रीडालुलितललितं विश्लथत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाल्भुवनमदन त्वत्प्रियास्त्वां विलेपु एवं प्रायैर्विवशवचनैराकुला गोपिकास्तास्त्वत्सन्देशैः प्रकृतिमनयल् सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयल् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरतिमिथ सैव चोत्स्वापलापाः चेष्टाप्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि त्वल्प्रियो निर्जने माम् इत्थं वादैररमयदयं त्वल्प्रियाम् उल्पलाक्षीम् येष्यामिद्रागनुपगमनं केवलं कार्यभाराल्विश्लेषेऽपि स्मरणदृढता सम्भवान्मास्तु खेद ब्रह्मानन्दे मिलति न चिरात्सङ्गमो वा वियोगस्तुल्यो वा स्यादिति तव गिरा सोकरोन्निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु।
इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयौघाल् मा